देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्यां श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनम् सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदम् राजवश्यकरं दिव्यं गुह्याद्गुह्यतरं परम् दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदम् पद्मादीनं परान्तानां निधीनां नित्यदायकम् समस्तदेव संसेव्यम् अणिमाद्यष्टसिद्धिदम् किमित्र बहुनोक्तेन देवी प्रत्यक्षदायकम् तव प्रीत्याद्य वक्ष्यामि समाहितमनः शृणु अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता। अस्य श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्र महामन्त्रस्य महालक्ष्मीस्तु देवता। क्लीं बीजम् पदमित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करन्यास इत्यादि प्रकीर्तितः। ध्यानम् वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्याम् अभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिस्सेवितां पार्श्वे पङ्कजशङ्खपद्मिनिधिभिः युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचां पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम्। अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्रोधकामाक्षीं सम्भवाम्। अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम् अशोकाममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरम्। पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरं देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियम् भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैण्यसौम्यं शुभप्रदां नृपवेशगतानन्दां वरलक्ष्मी वसुप्रदां
शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविवह ब्रह्मेन्द्रगङ्गाधराम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनी विश्वमातः क्षीरोदये कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपेत् विद्वान् षण्मासविञ्जितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत् न यत्नतः देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रितः भृगुवारे शतं धीमान् पठेत् वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बापरं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः भुक्ता तु विपुलान् भोगान् अन्ते सायुज्ञमाप्नुयात् प्रातःकाले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवीं सर्वाभरणभूषिताम् सर्वाभरणभूषिताम् इति श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। ॐ श्रीं ह्रीं क्लीं महाकुबेरमङ्गल सर्वभाग्यसुदर्शनचक्रः पद्मगदायुधश्री लक्ष्मीनारायण देवाय नमः। ॐ श्रीं ह्रीं क्लीं धनकुबेरदेवाय नमः। ॐ श्रीं ह्रीं क्लीं ज्ञानकुबेरदेवाय नमः। ॐ श्रीं ह्रीं क्लीं वीरकुबेरदेवाय नमः। ॐ श्रीं ह्रीं क्लीं योगकुबेरदेवाय नमः। ॐ श्रीं ह्रीं क्लीं सर्वसौभाग्यकुबेरदेवाय नमः। ॐ श्रीं ह्रीं क्लीं सर्वतेजस्कुबेरदेवाय नमः। ॐ ह्रीं श्रीं क्लीं जनवस्य कुबेरदेवाय नमः। ॐ श्रीं ह्रीं क्लीं कान्तशक्तिकुबेरदेवाय नमः। ॐ
श्रीं ह्रीं क्लीं जय विजय कुबेरदेवाय नमः। ॐ श्रीं ह्रीं क्लीं ऐं लक्ष्मीं श्रीलक्ष्मी श्रीलक्ष्मी कमलधारिण्यै सिंहवाहिन्यै नमः। श्रीधनाकर्षण श्रीमहालक्ष्मी सहित श्रीकुबेर मूलमन्त्रः। श्रीधनद सौभाग्य लक्ष्मी कुबेर वैश्रवणाय मम कार्यसिद्धिं कुरु स्वाहा। श्रीमहालक्ष्मी गायत्री ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्रीकुबेर गायत्री ॐ यक्षेशाय च विद्महे वैश्रावणाय धीमहि तन्नो धनदः प्रचोदयात्। श्रीलक्ष्मी कुबेर गायत्री ॐ ह्रीं श्रीं धनलक्ष्मी च विद्महे कुबेरयुक्ता च धीमहि तन्नो लक्ष्मी कुबेरौ प्रचोदयात्। श्रीमहालक्ष्मी महामन्त्रः ॐ श्रीं ह्रीं ऐं क्लीं नमो विष्णुवल्लभायै महामायै जगज्जनन्यै वातस्सविलायै सकलाभीष्टदानदीक्षितायै वाग्नस्थितपूरकायै सर्वस्थितिमूलधनायै श्रीकुबेर सहितायै श्रीकुबेर सहितायै श्रीकुबेर सहितायै।